यन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन च अद्य पुनरेकवारम् आश्विनमासे शुक्लपक्षे त्रयोदश्यां परं चतुर्दश्यां भृगुवासरे एतदनुसारम् अक्टोबर् मासस्य 27तमे दिनाङ्के 23-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषाम् एकतन्त्रेण स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं विवेकचूडामणिरतिग्रन्थस्य यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र जीवात्मपरमात्मनोः जीवब्रह्मणोः कः भेदः, किं तत्र तात्पर्यम् अस्ति, तयोः विरोधः वा न इत्यस्मिन् सन्दर्भे काचित् चर्चा चलति। तयोर्विरोधो यमुपाधिकल्पितो न वास्तवः कश्चिदुपाधिरेषः ईशस्य माया महदादिकारणं जीवस्य कार्यं शृणु पञ्चकोशम्। एतयोर्द्वयोर्भेदः नास्ति। यदि भेदः अस्ति चेत् अध्यासजनितभेदः अस्ति। अध्यासशब्दस्य अर्थः अस्ति मिथ्याज्ञानं, भ्रान्तिः। तेन कारणेन भ्रमः समुत्पन्नः भवति। यावदज्ञानमस्ति, यावद् मिथ्याज्ञानमस्ति तावत् कालपर्यन्तं सर्वत्र भेददृष्टिः अस्ति। यदा ज्ञानं भवति तदानीम् अभेददृष्टिः आगच्छति। तदस्माभिः ज्ञातुम् एकः प्रयासः कृतः। कयोर्द्वयोर्मध्ये भेदः नास्ति तर्हि व्यष्टि समष्ट्योः भेदः नास्ति। तर्हि प्रश्नः भवति, व्यष्टिः अर्थात् किं, समष्टिः अर्थात् किम्? तर्हि व्यष्टिः अर्थात् जीवः, समष्टि अर्थात् येन एकेन ब्रह्मणा रचितम् इदं सम्पूर्णं जगत् अर्थात् समष्टिः। एवं प्रकारेण यदा मनुष्यः त्रिभिः शरीरैः विचारं करोति तावद् व्यष्टिः। एकं शरीरमस्ति स्थूलशरीरम्,
एकं शरीरमस्ति सूक्ष्म शरीरं, तृतीयं शरीरमस्ति कारण शरीरं। यावत् कालपर्यन्तं शारीरिक दृष्ट्या विचारः भवति। अत्र शारीरिक दृष्ट्या नाम त्रिभिः शरीरैः विचारः। स्थूल शरीरेण कश्चित् विचारः, सूक्ष्म शरीरेण कश्चित् विचारः, कारण शरीरेण कश्चित् विचारः। तावत् कालपर्यन्तं सः मनुष्यः व्यष्टौ अस्ति इति अस्माभिः ज्ञेयम्। शारीरिक रचनायाः एव विचारः भवति चेत् तत्र व्यष्टिः अस्ति। किन्तु यदि हिरण्यगर्भः अर्थात् ब्रह्मा विचारयति, एवं प्रकारेण ईश्वरः परमात्मा मनुष्यस्य कल्याणाय किमपि विचारयति चेदत्र सर्वत्र अस्ति समष्टिः। अत्र द्वयोः भेदः कश्चित् दर्शितः अस्ति। तर्हि एवं प्रकारेण मनुष्यस्य इच्छया स्वल्पं कार्यं भवति, किन्तु परमात्मनः अपि एका इच्छा अस्ति, परमात्मनः अपि एका वासना अस्ति। यथा मनुष्यस्य काचित् वासना, वासना शब्दस्य अर्थः अस्ति इच्छा, अभिलाषा, आकांक्षा। तर्हि तद्वत् मनुष्यस्य भवति इच्छा मनुष्यानुगुणम्, ईश्वरस्य इच्छा भवति ईश्वरस्यानुगुणम्। तर्हि अत्र मनुष्यस्य इच्छा लघ्वी अस्ति, तद्वत् परमात्मनः इच्छा, परमात्मा अपि इच्छां करोति। का इच्छा वर्तते परमात्मनः? तर्हि परमात्मनः एव प्रथमा इच्छा अस्ति परमात्मनः। का इच्छा प्रथमा? तर्हि इच्छा अस्ति एकोऽहं बहुस्यां प्रजायै, अहम् एकस्मात् विविधानि रूपाणि, बहुनि रूपाणि धर्तुम् इच्छामि इति। यथा अस्माकं जन्मानि सन्ति तद्वत् परमात्मनः अपि सन्ति। कारणम् ईश्वरः एव, श्रीकृष्णः एव भगवद्गीतायाम् अर्जुनम् उद्दिश्य कथयति, बहूनि मे व्यतीतानि जन्मानि तव चार्जुन, ममापि बहूनि जन्मानि व्यतीतानि तवापि बहूनि जन्मानि व्यतीतानि, किन्तु एकः एव भेदः, जीवस्यापि बहूनि जन्मानि सन्ति, ईश्वरस्यापि बहूनि जन्मानि सन्ति। प्रश्नः भवति, तर्हि द्वयोः मध्ये कः भेदः? तर्हि अस्माकं जन्मनां ज्ञानं नास्ति, ईश्वरः जानाति कदा, कथं, केन रूपेण, किं प्रयोजनम् आगमनस्य, तत्सर्वं जानाति। परमात्मनः यावन्ति जन्मानि सन्ति तेषां सर्वेषां जन्मनां ज्ञानमस्ति, किन्तु अस्माकं जन्मनां ज्ञानं नास्ति। पूर्वजन्मनि अस्माकं का स्थितिः आसीत् तदपि वयं न जानीमः चेत् विविधानां जन्मनां तु का कथा, किन्तु परमात्मा कथयति। श्रीमद्भगवद्गीतायां 4थे अध्याये कथयति, इमं विवस्वते योगं प्रोक्तवानहम् अव्ययम् विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत्। एवं प्रकारेण एवं परंपरा प्राप्तो योगो नष्टः परन्तपः। एतस्मिन् अध्याये यदा परमात्मा कथयति सर्वादौ अयं योगः मया कस्मै कथितः, पश्चात् कस्मै कथितः, तेन कुत्र गत्वा एतदुक्तम्, इयं या परंपरा तत्र दर्शिता, तस्मिन् समये अर्जुनस्य हृदि एकः प्रश्नः समुत्पन्नः भवति। विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत्, एते तु पूर्वाचार्याः सन्ति, बहु पूर्वं सञ्जाताः। तर्हि तस्मिन् समये का भवतां स्थितिः आसीत्? तदा भगवान् श्रीकृष्णः उत्तरं ददाति, उत्तरति। एवं च कथयति, बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन। हे अर्जुन, ममापि बहूनि जन्मानि व्यतीतानि, तवापि बहूनि जन्मानि व्यतीतानि, किन्तु मम जन्मानि कानि, कुत्र, कीदृशानि आसन् तदहं जानामि, त्वं न जानासि। तर्हि अत्र तदेव तादृशमेव उक्तमस्ति यत् मनुष्यस्यापि जीवस्यापि एका वासना अस्ति, परमात्मनः अपि एका वासना अस्ति। परमात्मनः वासना, इच्छा सा वर्तते यदहम् एकोऽहं बहुस्यां प्रजायै, मया विविधानि रूपाणि धृत्वा आगन्तव्यमस्ति अहम्। अतः 84 लक्ष परिमिताः योनयः अर्थात् किम्? परमात्मनः एव विविधानि रूपाणि। एतेषां सर्वेषां शरीराणां रूपाणां यदि संकलनं कृत्वा पुनः एकमेव स्वरूपं निर्माप्यते
चेद ईश्वरः एकः एव भवति। यथा विश्वरूपदर्शने परमात्मा एकस्मिन् शरीरे सर्वं दर्शयति, विभूतियोगे परमात्मा विविधेषु रूपेषु स्वात्मानं दर्शयति। अहम् अत्र अत्र एनम् रूपं धृत्वा इदमिदं रूपं धृत्वा अहम् अत्र उपस्थितः अस्मि, किन्तु एतत् सर्वं मयि उपस्थितमस्ति इति द्वयोः अध्याययोः अयमेव सारः वर्तते। कुत्र केन रूपेण अहमस्मि इति एकम्, एवं च मयि किं किम् अस्ति इति एकं रूपम्। एवं प्रकारेण द्विविधं रूपं परमात्मना दर्शितं वर्तते। एकं रूपं दर्शितं विभूतियोगे, द्वितीयं रूपं दर्शितं विश्वरूपदर्शनयोगे। तर्हि एवं प्रकारेण एतस्य जगतः निर्माणं परमात्मना कृतं। तर्हि जगत् निर्माणे अपि परमात्मनः काचित् इच्छा अस्ति, काचित् वासना अस्ति इति कृत्वा तेन जगत् निर्मितं। नान्यथा जगतः निर्मातुं किं प्रयोजनम्? एतस्य निर्माणं कथं, किमर्थं, कारणं किम्? यदि तेन जगत् न निर्मितं तर्हि का हानिः? यदि तेन मनुष्याः न रचिताः तस्य का हानिः? यदि तेन विविधाः जीवाः न निर्मिताः, न सृष्टाः, न सर्जिताः चेत् का हानिः? न कापि हानिः। तथापि तस्य इच्छा अस्ति, एका विशिष्टा विलक्षणा इच्छा अस्ति, यदि एकोऽहं बहुस्यां प्रजाये मया विविधानि रूपाणि धृत्वा गन्तव्यमस्ति इति कृत्वा सः आगतः। पश्चात् तेन रचितं। यावत् कालपर्यन्तम् एतस्मिन् जगति ईश्वरः क्रीडति वा क्रीडितुम् इच्छति तावत् कालपर्यन्तं जगत् चलति। पश्चात् विचारयति, ओ इदानीम् एतत् जगत् पुरातनं जातं, न रोचते, तर्हि पुनः स एव ईश्वरः अपराम् इच्छां कृत्वा जगतः संहारं करोति, पुनः जगतः विलीनं भवति। कालक्रमेण पुनः स एव परमात्मा, तदेव ब्रह्म जगन्निर्माणे पुनः एकां विशिष्टाम् इच्छां करोति, पुनः जगत् निर्माणं भवति, पुनः पालनं, पुनः संहारः। एवं प्रकारेण यात्रा चलति। तर्हि परमात्मनः इच्छया भवति। अस्माकं भारतीय परम्परायां तु इदमेकम् आश्वासनं दातुं वाक्यं वर्तते। यदा यत्किमपि भवति वयं किं वदामः? भगवदिच्छा। ईश्वरस्य इच्छया एव इदं सर्वं भवति। अस्माकं तु न किमपि चलति। कश्चित् शुभप्रसङ्गः भवति वा अशुभप्रसङ्गः भवति। अस्माभिः प्रायः एतदेव वचनम् उच्यते, येन एकम् आश्वासनं मिलति। कारणं यत्किमपि भवति भगवदिच्छया भवति। तर्हि अत्रापि परमात्मनः इच्छा वर्तते, किन्तु जीवात्मनः इच्छा काचित् सीमिता अस्ति, परमात्मनः इच्छा असीमिता अस्ति। परमात्मनः इच्छायाम् अस्माकं गणितं न चलति, अस्माकम् इच्छायामपि अस्माकं गणितं न चलति, किन्तु तथापि तत्र किञ्चित् स्वाधीनम् अस्ति, अस्माकं नियन्त्रणे अस्ति इति कृत्वा वयं तथा विचारयामः। परमात्मा तादृशः नास्ति। तर्हि समष्टेः काचिद् वासना अस्ति, व्यष्टेः काचिद् वासना अस्ति। अर्थात् जीवस्य काचिद् वासना एवं च ईश्वरस्य काचिद् वासना वर्तते। द्वयोः मध्ये भेदः अस्ति। यः मनुष्यः यस्मिन् क्षेत्रे अस्ति, यस्मिन् वातावरणे अस्ति, तथा सः विचारयितुं शक्नोति। एकः बालकः अस्ति, सः इच्छति, सः किम् इच्छति? बालकस्य इच्छा का भवति? क्रीडनकानि भवन्तु, क्रीडनकानि वा बालकस्य अधिकाधिका इच्छा भवति, यदहं मातुः स्तन्यपानम् इच्छामि। बालकस्य इयमेका इच्छा भवति। स एव बालः यदा वृद्धिं गच्छति किम् इच्छति? एकं विशालं भवनम् इच्छति, व्यवसायम् उद्योगं वा इच्छति, अधिकाधिकं धनोपार्जनम् इच्छति, यन्त्राणि इच्छति, यानानि इच्छति। स एव बालः यदा वृद्धिं गच्छति। इच्छायां परिवर्तनं, किन्तु सीमिता इच्छा अस्ति। परमात्मनः इच्छा का अस्ति तद्वयं न जानीमः। सः कदा किं कर्तुम् इच्छति इति वयं न जानीमः। अतः व्यष्टेः काचिद् वासना, समष्टेः काचिद् वासना, किन्तु द्वयोः मध्ये भेदः अस्ति। एतादृश एव भेदः। यावद् यस्य सामर्थ्यमस्ति तावदेव सः विचारयति, अधिकं न विचारयति। प्रथमा कक्षायां यः छात्रः पठति सः किं विचारयति? प्रथमा कक्षायां ये ग्रन्थाः सन्ति ते एव ग्रन्थाः मया उपासनीयाः सन्ति। पुनः स एव बालः शास्त्रीकक्षायाम् आगच्छति चेत् विचारयति, इदानीं शास्त्रीकक्षायां पठामि, मया एतत् सर्वं पठित्वा पुनः परीक्षा देया वर्तते, उत्तमं फलं परीक्षायाः प्राप्तव्यमस्ति, इयम् इच्छा। पुनः यदा आचार्यकक्षायां प्रविशति तदानीं सः पुनः विचारयति, अहं स्वर्णपदकम् इच्छामि इति कृत्वा अहं परिश्रमं कृत्वा एतदेतत् करिष्यामि।
पश्चात् विचारयति इदानीम् अहं व्यवसायम् इच्छामि, कुत्रचित् पाठशालायां कुत्रचित् विद्यालये वा अहं पाठयितुम् इच्छामि, येन मम धनोपार्जनं भवेत्, मम परिवारस्य रक्षणं भवेत्, योगक्षेमं सर्वेषां चलेत्। एतादृशं यथा यथा सः वृद्धिं गच्छति तथा तथा इच्छा अपि काचित् परिवर्तनशीला भवति। किन्तु परमात्मनः काचित् इच्छा अस्ति। परमात्मनः तिस्रः एव इच्छाः सन्ति। एका इच्छा अस्ति जगत् निर्माणं, द्वितीया इच्छा अस्ति जगतः पालनं, तृतीया इच्छा अस्ति जगतः संहारः। कालक्रमेण एतत् चक्रं चलति, अन्यत् किमपि नास्ति। विविधानां जीवानाम् उत्पत्तिः प्रथमा इच्छा। ये जीवाः समुत्पन्नाः सन्ति तेषां जीवानां परिपालनं द्वितीया इच्छा। पुनः कालक्रमेण तेषां सर्वेषामपि जीवानां संहारः तृतीया इच्छा। एतासु इच्छासु एव परमात्मनः सर्वम् आगच्छति। किन्तु अस्माकम् इच्छाः परिवर्तनशीलाः सन्ति। बाल्यकालात् आरभ्य वृद्धावस्थां यावत् यदि अस्माभिः गणना क्रियते चेत् नैकाः इच्छाः सन्ति, किन्तु स्वाधीनाः इच्छाः सन्ति। तत्र स्वार्थभावः अपि भवति। स्वजीवनं केन्द्रीकृत्य एव मनुष्यः जीवः विचारयति। अतः जीवस्य इयम् एका मर्यादा। कथनस्य तात्पर्यम् अस्माभिः तथा न विचारणीयमिति न, किन्तु जीवः एतावदेव विचारयितुं शक्नोति। अधिकं विचारयितुं तस्य सामर्थ्यमपि नास्ति। यदि विचारयति चेत् न भवति, पुनः दुःखं भवति। अतः स्वसुखाय सर्वं विचारयति। मनुष्यस्य अयं स्वभावः, जीवस्य अयं स्वभावः। तर्हि अत्र परमात्मा किं विचारयति? परमात्मनः वैचारिकी सृष्टिः कीदृशी वर्तते? समष्टिः किं विचारयति? परब्रह्मणः वासना का, जीवात्मनः वासना का इत्यस्मिन् सन्दर्भे अत्र चर्चा चलति। यदि जीवात्मा विचारयति चेत् पञ्चकोशाधीनं विचारयति। अन्नम् इच्छति, अन्नमय कोशः, प्राणमय कोशः, मनोमय कोशः, विज्ञानमय कोशः, आनन्दमय कोशः, एतेषां कोशानां विचारः एकः। द्वितीयं त्रिभिः शरीरैः विचारयति। यत् सूक्ष्म शरीरात् केचन विचाराः, स्थूल शरीरात् विचाराः, एवं च कारण शरीरात् विचाराः। अतः शरीरैः एवं च तिस्रः अवस्थाः सन्ति। जाग्रतावस्था, स्वप्नावस्था, सुषुप्तावस्था। प्रायः मनुष्यः तुरीयावस्थायां न विचारयति वा तुरीयावस्था विषये न विचारयति। ये जनाः सन्ति, सामान्य जनाः सन्ति, ये शास्त्रं वा शास्त्राणि न जानन्ति, तादृशाः ये जनाः सन्ति, तेषां जनानां तिस्रः एव अवस्थाः सन्ति। जाग्रतावस्था, स्वप्नावस्था, सुषुप्तावस्था। तुरीयावस्थायाः चर्चा उपनिषत्सु वर्तते। उपनिषद् यात्रा येन कृता वर्तते सः जनः कदाचित् चतुस्रः अपि अवस्थाः सन्ति, तत्रापि अस्माभिः विचारः कर्तव्यः इति के विचारयन्ति। पुनश्च तुरीयावस्थायां तु किमपि विचारणीयमेव नास्ति। सा तु स्वाभाविकी वर्तते, परमात्मना प्रदत्ता एव निर्मिता अवस्था अस्ति इति कृत्वा तस्याम् अवस्थायाम् अस्माकं नियन्त्रणं न भवति। अतः तिस्रः अवस्थाः सन्ति। अतः मनुष्यस्य, जीवस्य, व्यष्टेः विचारयात्रा कुत्र वर्तते, कियती अस्ति? तर्हि पञ्चकोशात्मकं जीवनं वा पञ्चकोशात्मिकी यात्रा, त्रिभिः शरीरैः कृता इयं यात्रा वा तत्र विचाराः, एवं च तिस्रः अवस्थाः सन्ति, तासाम् अवस्थानां विचाराः वा यात्रा। एतावदेव एतस्य सामर्थ्यं वर्तते। ततः अधिकं किमपि विचारयितुं न शक्नोति। किन्तु ईश्वरः न जागृतावस्थायां, न स्वप्नावस्थायां, न सुषुप्तावस्थायाम्। ईश्वरस्य न स्थूल शरीरं, न सूक्ष्म शरीरं, न कारण शरीरम्। ईश्वरः न कदापि अन्नमय कोशे, प्राणमय कोशे, मनोमय कोशे, विज्ञानमय कोशे, आनंदमय कोशे। अतः एतेभ्यः वा एतैः सह ईश्वरस्य सम्पर्कः नास्ति, सम्बन्धः नास्ति। अतः सः अधिकम् अग्रिमं च किमपि विचारयति। एतदेकम् अस्माभिः अत्र मनसि धर्तव्यम्। जीवः वा जीवात्मा किं विचारयति, परमात्मा किं विचारयति, कस्य सामर्थ्यं कियदस्ति, कियत् सामर्थ्यम्। तर्हि एतस्य अत्र चर्चा काचित् कृता वर्तते। तयोर्विरोधः, किन्तु अत्र विरोधः नाम अन्ततो गत्वा एकमेव अस्ति। यदि जीवात्मा एव परमात्मा अस्ति चेत् जीवात्मा यद् विचारयति तत् परमात्मा अपि विचारयति। किन्तु शरीरं प्राप्य सः जीवः जीवसंज्ञां प्राप्नोति, एवं च सीमितं विचारयति। यदा एकस्मिन् घटे जलमस्ति,
चेत् तत् जलं सीमितं भवति। घटे एक चषकात्मकं जलमस्ति इति अस्माभिः विचार्यते। उदाहरणरूपेण अहम् इदं कथयामि, सावधानेन अस्माभिः श्रोतव्यम्। एकः घटः अस्ति, तस्मिन् घटे एकः एव चषकः, येन चषकेन अस्माभिः तत्र जलं पूरितम् अस्ति। अस्माभिः किमुच्यते? एतस्मिन् घटे एकः चषकः वा चषकात्मकं जलम् अस्ति, ततोप्यधिकं जलं नास्ति। पश्चात् स एव घटः पुनः समुद्रं गत्वा यदि अस्माभिः समुद्रे तत् जलं क्षिप्तं, पश्चात् अस्माभिः किमुच्यते? तर्हि घटे चषकात्मकं जलमासीत्, तदिदानीं व्यापकत्वं प्राप्नोति। सम्पूर्णस्य समुद्रस्य, सागरस्य, रत्नाकरस्य जलमस्ति, तत् जलं सर्वं जलमस्ति। घटे अपि जलमासीत्, किन्तु तस्य घटस्य जलं यदा समुद्रे अस्माभिः क्षिप्तं, स्थापितं, योजितं, तस्मिन् समये तस्य जलस्य व्याप्तिः जाता। तद्वत् इदं शरीरम् एकः घटः, एतस्मिन् घटे यत् जलमस्ति तत् जलं तया दृष्ट्या एव भवति इति कृत्वा चषकात्मकं जलमस्ति इति कृत्वा चषकात्मक जलसंज्ञया एव परिचयः भवति। किन्तु घटाकाशः, मठाकाशः, एतादृशी चर्चा आगच्छति न्यायदर्शने। किन्तु अत्र अस्माभिः तद् ज्ञेयमस्ति यद् घटस्य जलं यदा समुद्रे पूरितं भवति, पश्चात् तस्य जलस्य व्याप्तिः भवति। व्यष्टिः यदा समष्टौ आगच्छति तदानीं तस्य व्यापकता भवति। यावत् कालपर्यन्तं शरीरमस्ति तावत् कालपर्यन्तं लघ्वी लघ्वी इच्छा अस्ति, किन्तु यदा एतत् शरीरं नष्टं भवति, इदं जीवतत्त्वं यदानीं ब्रह्मतत्त्वे लीनं भवति, तस्मिन् समये तस्य तादृशीरेव अवस्था, तादृशीरेव क्षमता भवति, यादृशी क्षमता वर्तते परमात्मनः, परब्रह्मणः। तर्हि शरीरं गृहीत्वा तु अस्माभिः सीमित बुद्ध्या एव सर्वं विचार्यते। अत्र बुद्धि वर्तते कारणरूपा, अत्र अध्यासः अस्ति, मिथ्याज्ञानमस्ति इति कृत्वा भेदः अस्ति। कथनस्य इदं तात्पर्यम्। यदा समुद्रे जलम् अवलोक्यते तस्मिन् समये मनुष्यः बहु दीर्घं विचिन्त्य न कथयति यत् अत्र नदीनां, बह्वीनां नदीनां जलमस्ति, केनचित् जनेन अत्र आगत्य घटः पुनः रिक्तः कृतः, चषकात्मकं जलमत्र पूरितम्, आकाशात् पतितं तोयम्, अत्र तदपि जलमस्ति, तेन कारणेन अत्र समुद्रे जलराशिः अस्ति इति तावत् न विचारयति। स कथयति समुद्रः अस्ति, रत्नाकरः अस्ति, जलनिधिः अस्ति, जलराशिः अस्ति, अतः समानरूपेण सम्पूर्णोऽपि समुद्रः, सम्पूर्णः समुद्रः तेन विलोकितः, अर्थात् जलसंग्रहः अत्र अस्ति। तद्वत् शरीरं त्यक्त्वा, घटं त्यक्त्वा यदा सः लीनं भवति तस्मिन् समये व्यापकता आगच्छति। पश्चात् सः तेन प्रकारेण बहु विस्तृतं विचारयति। तावत् कालपर्यन्तं लघु लघु विचाराः भवन्ति। तर्हि मनुष्यस्य, व्यष्टेः, जीवस्य इयम् एका मर्यादा वर्तते। तथापि यदि सः भेदं करोति चेत्, ईश्वरः यदि भेदं करोति चेत् तत्र कारणमस्ति माया। द्वितीयं कारणमस्ति महत्तत्त्वं। महत्तत्त्वं नाम बुद्धितत्त्वं। यावत् कालपर्यन्तं बुद्धिः मध्ये आगच्छति तावत् कालपर्यन्तं खण्डात्मिका बुद्धिः अस्ति। खण्डात्मिका। संस्कृतभाषायाम् एकः शब्दः अस्ति पंडितः। एतस्य शब्दस्य कः अर्थः भवति? पंडा यस्यास्ति इति पंडितः। अत्र पंडा इत्यस्य अर्थः अस्ति शास्त्रात्मिका बुद्धिः। यस्य मनुष्यस्य बुद्धिः शास्त्रे एव रममाणा भवति सः पंडितः। पंडितशब्दस्य एतादृशः अर्थः भवति। तर्हि शास्त्रे एव विचारं कृत्वा शास्त्रे एव रममाणा बुद्धिः भवति। शास्त्रे एव रममाणा बुद्धिः भवति चेत् शास्त्रेऽपि पुनः भेदाः तु समुत्पन्नाः भवन्ति। इदानीं मम बुद्धिः न्यायदर्शने रमते, इदानीं मम बुद्धिः सांख्यदर्शनं पठति, इदानीं मम बुद्धिः पुराणे अस्ति, इदानीं मम बुद्धिः विवेकचूडामणौ अस्ति। तर्हि एवं प्रकारेण तत्र ग्रन्थानां विभाजनं कृत्वापि या भेददृष्टिः दर्शिता, तेन कारणेन खण्डात्मिका इयं बुद्धिः। बुद्ध्याः इदं कार्यं वर्तते। किं कार्यमस्ति? भेददृष्टिः। तत्र भेदाः, विविधाः भेदाः।
अस्माभिः विचार्यते इयं कर्पट्टिका अस्ति, इयं स्थूलकर्पट्टिका अस्ति, सूपः अस्ति, ओदनमस्ति, जलमस्ति, पात्रमस्ति, गृहमस्ति, दूरदर्शनमस्ति, चलचित्रमस्ति, वर्तमानपत्रमस्ति, यन्त्रमस्ति, सर्वेषां पदार्थानां वस्तूनां परिचयः दीयते। केन कारणेन? तत्र मूलं कारणं किम्? बुद्धिः। किमर्थं? कारणं सा बुद्धिः एव भेदं जनयति इति कृत्वा वयं वदामः एतदेतदस्ति, एतदेतदस्ति, तत्र अस्ति, एतदत्र अस्ति। तर्हि एवं प्रकारेण या व्यवस्था अस्माभिः व्यवहारात्मिका या दृष्टिः अस्ति, व्यवहारात्मिका या बुद्धिः अस्ति, तेन कारणेन तया कारणेन वा इदं भवति। तदर्थं तत्र एकः शब्दः प्रदत्तः वर्तते। विस्तृतफलके यदि विचारः कर्तव्यः चेत् इयम् एका माया, येन कारणेन अस्माभिः विभाजनं क्रियते सर्वेषाम्। अयं कपोतः अस्ति, अयम् अश्वः अस्ति, अयं गजः अस्ति, अयं समुद्रः अस्ति, यत्किमपि अस्माभिः परिचयरूपेण यद्यदुच्यते अस्माकं सर्वेषां पुरस्तात् यत्किमपि अस्ति तस्य परिचयाय अस्माभिः यत्किमपि उच्यते तत्र प्रायः भेदं कृत्वा एव उच्यते। नान्यथा अस्माभिः समुद्रस्य दर्शनं क्रियते वा, अश्वस्य दर्शनं वा, गजस्य दर्शनं वा, मन्दिरं गत्वा जनानां परिचयः यद् इदं गणेशमन्दिरमस्ति, इदं शिवमन्दिरमस्ति, इदं देव्याः मन्दिरमस्ति, तत्रापि भेददृष्टिः। नान्यथा शास्त्राणि पठित्वा तु अभेददृष्ट्या एव परिचयः देयः भवति। सर्वत्र ब्रह्मतत्त्वमस्ति। अश्वे अपि, गजे अपि, समुद्रे अपि, देव्याः मन्दिरे अपि, गणेशस्य मन्दिरे अपि, सर्वेषु मनुष्येषु, सर्वेषु जीवेषु, सर्वेषु प्राणिषु, सर्वेषु पशुषु एकमेव ब्रह्मतत्त्वमस्ति। एतस्मिन् पशौ अपि ब्रह्मतत्त्वमस्ति, एतस्मिन् जीवे अपि ब्रह्मतत्त्वमस्ति इति पुनः भेदं कृत्वा न दर्शनीयं, न वक्तव्यं। नान्यथा आदौ भेदः कृतः पश्चात् ब्रह्मतत्त्वं दर्शितम्। इदमपि ब्रह्मतत्त्वम्, इदमपि ब्रह्मतत्त्वम्, एवं प्रकारेण उक्तं चेत् नान्यथा एतस्मिन् मन्दिरे, एतस्मिन् शरीरे, एतस्मिन् पशौ आदौ तस्य लघुपरिचयः, पश्चात् तत्र ब्रह्मणः उपस्थापनम्, एतादृशं न। यद् अवलोक्यते तत्र सर्वं खल्विदं ब्रह्म, सर्वं खल्विदं ब्रह्म, एतादृशः परिचयः दातव्यः भवति। कालक्रमेण भवति। अभेददृष्टिः यदा आगच्छति, अभेददृष्टिः यदा विकसिता भवति, तदानीम् एतादृशः भावः समुत्पन्नः भवति यत् सर्वं खल्विदं ब्रह्म, मम नेत्रयोः पुरस्ताद् यत्किमपि अस्ति, यत्किमपि अस्ति, सर्वं ब्रह्ममयं जगत्। एतादृशः भावः अस्माभिः तत्र कृतः वर्तते। तर्हि अत्र अनेन श्लोकेन भगवत्पादैः पुनः उक्तं तयोः विरोधः नास्ति। कल्पितः भेदः अस्ति किन्तु नास्ति। एकः दुर्योधनः अस्ति, एकः अर्जुनः अस्ति, किन्तु कल्पितः भेदः वर्तते। प्रसिद्धा कथा अस्ति। द्रोणाचार्यः कथयति, एकवारं दुर्योधनाय कथयति, गच्छतु हस्तिनापुरं गत्वा कश्चित् सज्जनः अस्ति वा न इति ज्ञात्वा आगच्छतु। एवं युधिष्ठिराय अपि उक्तं, गत्वा अन्वेषणं कृत्वा आगच्छतु। अस्ति कश्चित् दुर्जनः, दुर्योधनेन सज्जनः न लब्धः, तत्र हस्तिनापुरे एकोऽपि सज्जनः नास्ति इति उक्तं। युधिष्ठिरः आगतः, पृष्टं त्वया कश्चित् दुर्जनः लब्धः? युधिष्ठिरः कथयति, सम्पूर्णं नगरं भ्रमित्वा अहम् आगतः, किन्तु अत्र मया एकोऽपि दुर्जनः न दृष्टः। तर्हि अत्र कारणभूतं तत्त्वं किम्? अत्र कारणभूतं तत्त्वमस्ति दृष्टिः। एवं च शास्त्राणि पठित्वा पठित्वा, शास्त्राणि श्रुत्वा श्रुत्वा अस्मासु एतादृश्याः दृष्टेः विकासः भवति। अस्माकं दृष्टिः तादृशी विकसिता भवति। अतः शास्त्राणि पठनीयानि। यस्तु संचरते देशान्, यस्तु सेवेत पंडितान्, तस्य विस्तारिता बुद्धिः तैलबिन्दुरिवाम्भसि। शास्त्राणि पठित्वा प्रथमः लाभः कः भवति? शास्त्राणाम् अध्ययनेन प्रथमः लाभः कः? तर्हि अत्र उक्तमस्ति तस्य विस्तारिता बुद्धिः। सः बहु विस्तृतं विचारयति। पश्चात् लघुता ग्रन्थिः तत्र न भवति। कश्चित् लघुता ग्रन्थिः न भवति तत्र। अतः शास्त्राणाम् अध्ययनेन, महापुरुषाणां सेवया किं भवति? तस्य विस्तारिता बुद्धि। यः अधिकान् देशान् भ्रमित्वा आगच्छति तस्यापि बुद्धिः विस्तृता भवति। एतस्मिन् श्लोके यदि बुद्ध्याः विकासः कर्तव्यः अस्ति, यदि वयं विचारयामः यदस्माकं बुद्धिः विस्तृता भवेत्,
बहु विस्तृता भवेत्। एतादृशः यदि विचारः अस्ति चेत् किं कर्तव्यं तदर्थं त्रयः उपायाः दर्शिताः। यस्तु संचरते देशान्, यात्रा कर्तव्या। यः अधिकम् अटति, अधिकं भ्रमति, अधिकां यात्रां करोति, तस्य बुद्धिः विस्तृता भवति। एकः जनः अस्ति, तेन जनेन यदा यदा अवसरः आगच्छति तदा तदा सः प्रयागराजं गत्वा वा कुम्भं गत्वा महाकुम्भं गत्वा येषां स्नानानां महत्त्वम् अस्ति तानि सर्वाण्यपि स्नानानि कृतानि। माघस्नानम् अस्ति वा कुम्भस्नानम् अस्ति वा यत्किमपि तत्र स्नानमहिमा अस्ति तत्पूर्णतया क्रियते। पश्चात् कालक्रमेण तस्य बुद्धिः विस्तृता भवति। मया नासिकेऽपि कुम्भः कृतः, मया उज्जयिन्यामपि कृतः, मया तत्र हरिद्वारेऽपि कृतः, मया प्रयागराजेऽपि कुम्भः कृतः। पश्चात् तस्य बुद्धिः विस्तृता भवति। अत्र कुम्भस्य उदाहरणं वा महाकुम्भस्य उदाहरणं तेन कारणेन ददामि येन आध्यात्मिकयात्रया अपि अत्र काचित् बुद्धिः विलक्षणा जाता इति अस्माभिः प्रतीयते। एवं च यः मनुष्यः विविधान् देशान् अटित्वा भ्रमित्वा आगच्छति तस्यापि बुद्धिः विस्तृता भवति। कारणं सः जानाति कस्मिन् देशे कीदृशाः जनाः सन्ति। अतः जगतः व्यापकं ज्ञानं जातम्, अतः बुद्धिः विस्तृता जाता। अतः यस्तु संचरते देशान्। द्वितीयः उपायः अस्ति यस्तु सेवेत पंडितान्। यह पंडितानाम् उपासनां करोति, पंडितानां सेवां करोति, तस्यापि बुद्धिः विस्तृता भवति। भवतु शास्त्राणि न पठति, विविधानां देशानाम् अटनं भ्रमणं न करोति, किन्तु केवलं पंडितानां सान्निध्यं प्राप्नोति, महापुरुषाणां सेवां करोति चेदपि तस्य बुद्धिः विस्तृता भवति। कारणं सः कालक्रमेण शनैः शनैः सः जानाति यत् महापुरुषः कया रीत्या कस्मिन् समये किं विचारयति। एतादृशाः अपि विचाराः भवन्ति। इत्थमपि विचारयितुं शक्यते। कारणं महापुरुषाणां या विचारणा वर्तते सा तु विलक्षणा भवति, विशिष्टा काचित् विचारणा भवति। तद् ज्ञात्वा श्रुत्वा पुनः सा बुद्धिः विस्तृता भवति। एवं च तृतीयः उपायः दर्शितः वर्तते यस्तु सेवेत पंडितान् तस्य विस्तारिता बुद्धिः तैलबिन्दुरिवाम्पसि। शास्त्राणि पठित्वा शास्त्राणि श्रुत्वा पुनः बुद्धिः विस्तृता भवति। अस्माकं वैचारिकी यात्रा बहु दीर्घा भवति इति अत्र प्रोक्तं वर्तते। अतः मनुष्यः विचारयति, किन्तु किं विचारयति, केन विचारयति? पंचकोशैः विचारयति, त्रिभिः शरीरैः विचारयति, तिसृभिः अवस्थाभिः विचारयति। अधिकाः विचाराः तत्र न सन्ति। अत्र अस्माकं विचारयात्रा तावती एव वर्तते। इतः अधिकं किमपि विचारयितुं क्षमता, पात्रता, योग्यता एव नास्ति। किन्तु सर्वं खल्विदं ब्रह्म एतादृशोऽपि कश्चित् एकः विचारः स्थिरः भवति। उपनिषत्सु ऋषिणा अयं विचारः प्रदत्तः वर्तते। अतः ऋषीणां चिन्तनं कीदृशं भवति? तेषाम् अभूतपूर्वं चिन्तनं भवति, अलौकिकं चिन्तनं भवति। उत्तररामचरिते एकः श्लोकः वर्तते, लौकिकानां हि साधूनाम् अर्थं वागनुवर्तते ऋषीणां पुनराद्यानां वाचमर्थोऽनुधावति। एतादृशः कश्चित् श्लोकः अस्ति। तर्हि मनुष्यः विचारयति चेत् सीमितं विचारयति, ईश्वरः विचारयति चेत् बहु विस्तृतं विशालं विचारयति। किन्तु विचारे भेदः अस्माभिः अनुभूयते किन्तु नास्ति। भेदः दृश्यते चेत् सः अध्यासः अस्ति, मिथ्या ज्ञानम् अस्ति, भेदः न कर्तव्यः इति अत्र कथनस्य तात्पर्यम् अस्ति। अतः एतस्य श्लोकस्य तात्पर्यं किम्? यस्य श्लोकस्य अस्माभिः अत्र चर्चा क्रियते तस्य श्लोकस्य तात्पर्यं किम्? न वास्तवः कश्चिदुपाधिरेषः। एतस्य श्लोकस्य द्वितीयं चरणं किम् अस्ति? तयोर्विरोधः अयम् उपाधिकल्पितः। अस्माभिः यः विरोधः कृतः यद् अयं जीवः इदं ब्रह्म, एतयोर्द्वयोर्मध्ये भेदः कृतः, सः भेदः उपाधिभेदः। वस्तूनां परिचयः अस्माभिः दीयते चेत् तत्र उपाधिभेदः अस्ति, उपाधिभेदः अस्ति। वायुं प्राप्तुं श्रोतांसि सन्ति, विविधानि श्रोतांसि सन्ति। व्यजनमपि वायुं ददाति, शीतयन्त्रमपि वायुं ददाति। एवमेव यदि अस्माभिः वातायनं द्वारम् उद्घाट्यते चेदपि बहिस्ताद् वायुः आगच्छति। विविधानि श्रोतांसि सन्ति, विविधाः उपायाः सन्ति, किन्तु अत्र उपाधिभेदः अस्ति। यद् व्यजनेन वायुः लब्धः, शीतयन्त्रेण वायुः लब्धः,
वा प्राकृतिकः कश्चित् वायुः अस्माभिः लब्धः, पर्यावरणात् एव वायुः लब्धः अस्ति, वायुः एव, किन्तु तथापि तत्र उपाधिभेदः। व्यजनस्य वायुः, शीतयन्त्रस्य वायुः, प्रकृतेः कश्चित् समुद्रतटे यदा अस्माभिः स्थीयते तदानीं तत्र एकः वायुः प्रवहति, सोऽपि वायुः, किन्तु अन्ततो गत्वा तात्पर्यं किम् आगतं? व्यजनस्यापि वायुः, शीतयन्त्रस्य वायुः, प्रकृतेः कश्चित् वायुः। अत्र नामसंज्ञया अस्माभिः विविधाः उपाधिभेदाः कृताः सन्ति, नान्यथा एकः वायुः एव अस्ति, सर्वत्र अस्ति, किन्तु उपाधिभेदः। पुनः अग्रे उक्तं न वास्तवः कश्चिद् उपाधिरेषः, अयं वास्तविकः भेदः नास्ति, कश्चिद् उपाधिः अस्ति, कश्चिद् अत्र भेदः, किन्तु तेन केन कारणेन भेदः? तर्हि अध्यास कारणेन भेदः। मिथ्या ज्ञानं यावदस्ति तावद् भेददृष्टिः अस्ति इति अस्माभिः स्वीकर्तव्यम्। यः मनुष्यः भेदं करोति तस्य अर्थः अस्ति इदानीमपि एतस्मिन् मिथ्या ज्ञानम् उपस्थितमस्ति इति कृत्वा भेदं करोति, नान्यथा नाहं मनुष्यो न च देव यक्षौ न ब्राह्मण क्षत्रिय वैश्य शूद्रः न ब्रह्मचारी न गृही वनस्थो भिक्षुर्न चाहं निजबोधरूपः, एवं प्रकारेण श्लोकः अस्ति। किन्तु मनुष्यः प्रारम्भदशायां भेदं करोति, यदयं ब्राह्मणः अस्ति, अयं क्षत्रियः अस्ति, अयं वैश्यः अस्ति, अयं शूद्रः अस्ति, एवं प्रकारेण भेददृष्टिः चलति। किन्तु यदा मिथ्या ज्ञानं नष्टं भवति, अध्यासस्य निवारणं भवति, पश्चात् तत्र भेददृष्टिः न भवति। माया कारणेन एतदस्ति, महत् बुद्धितत्वेन एतदस्ति, एवं च अज्ञानं यावदस्ति वा मिथ्या ज्ञानं यावदस्ति तावत् एतत् सर्वं भवति। अतः एतद् मास्तु इति अत्र भगवत्पादानां तात्पर्यं। सर्वं खल्विदं ब्रह्म, अयमेकः एव भावः अस्माभिः रक्षणीयः इति एतस्य श्लोकस्य तात्पर्यं। तत्र भेददृष्टिः नास्ति। समयः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्याम् अयं जनः अत्रैव विरमति। धन्यवाद पुरस्सरं पुनः। धर्मस्य विजयो भूयाद्, धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्, विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।